अहल्याकृतरामस्तोत्रम् अहल्योवाच अहो कृतार्तास्मि जगन्निवास ते पादाब्ज संलग्नरजः कणादहं स्पृशामि यत्पत्प्रजशङ्करादिभिः विमृग्यते रन्ध्रितमानसैः सदा अहो विचित्रं तव रामचेष्टितं मनुष्यभावेन विमोहितं जगत् चलस्रं चरणादिवर्जितः सम्पूर्णानन्दमयोतिमायिकः यत्पादपङ्कजपरागपवित्रगात्रा भागीरथिभवविरिञ्चिमुखान्पुनाति साक्षात् स एव मम ऋग्विषयो यदास्ते किं वर्ण्यते मम पुराकृतभागधेयम् भर्त्यावतारे मनुजाकृतिं हरिं रामाभिधेयं रमणीयदेहिनम् अनुत्तरं पद्मविशाललोचनम् भजामि नित्यं न परान् भजिष्ये यत्पादपङ्करजः श्रुतिभिः विमृत्यम् यन्नाभिपङ्कजभवः कमलासरश्च यन्नामसाररसिको भगवान्पुरारी तं रामचन्द्रमनिशं हृदि भावयामि यस्याावतारचरितानि विरिञ्चि लोके गायन्ति नारदमुखा भवपद्मजात्या आनन्दजाश्रुपरिषिक्तकुचाग्रसीमा वागीश्वरी च तमहं शरणं प्रपद्ये सोऽयं परात्मा पुरुषः पुराण एषः स्वयं ज्योतिरनन्त आद्यः मायातनुं लोकविमोहनीयां धत्ते परानुग्रह एष रामः अयं विश्वोद्धवसंयमानाम् एकः समायागुणबिम्बितो यः विरिञ्चि विष्वीश्वरनामभेधान् दत्ते स्वतन्त्रः परिपूर्ण आत्मा नमोऽस्तु ते राम तवाङ्क्रिपङ्कजम् श्रियादृतम् वक्षसी प्रियात् आक्रान्तम् एकेन जगत्त्रयम् पुराध्येयम् मुनीत्रैः अभिमानवर्जितैः जगताम् आदिभूतस्त्वम् जगत्त्वम् जगदाश्रयः सर्वभूतेष्वसंयुक्त एको भाति भवान् पर ओङ्कारवाचस्त्वं रामवाचामविषयः पुमान् वाच्यवाचकभेदेन भवानेव जगन्मयः कार्यकारणकर्तृत्वसफलसाधनभेदतः एको विभाषि रामत्वं मायया बहुरूपया त्वन्माया मोहितधियस्त्वाम् न जानन्ति तत्त्वतः मानुषं त्वाभिमन्यन्ते मायिनं परमेश्वरम् आकाशवत्त्वं सर्वत्र बहिरन्तर्गतो मनः असङ्गो ह्यचलो नित्यः शुद्धो बुद्धः सदव्ययः योषिन्मूढाहमज्ञाते तत्त्वं जाने कथं विभो तस्मात्ते शतशो राम नमस्कुर्याय मनन्यधीः देव मे यत्र कुत्रापि सिताया अपि सर्वदा त्वत्पादकमले सक्ता भक्तिरेव सदास्तु मे नमस्ते पुरुषाध्यक्ष नमस्ते भक्तवत्सल नमस्ते स्तु ऋषिकेश नारायण नमोऽस्तु ते प्रकाशं, करत्रुत शरचापं, कालमेघावभाषम् कनकरुचिरवस्त्रम् रक्तवत्कुण्डलाढ्यम् कमलविशदनेत्रम् सानुजम् रामबीडे स्तुत्वैवम् पुरुषम् साक्षाद्राघवम् पुरतः स्थितम् परिक्रम्य प्रणम्याशु सानुज्ञाता ययौ पतिम् अहल्यया कृतम् स्तोत्रम् यः पठद्भक्ति संयुतः स मुच्यतेऽखिलैः पापैः परम् ब्रह्मादिगच्छति पुत्रार्ते पटेत भक्त्या रामं हृदि निधाय च संवत्सरेण लभते वंध्या अपि सुपुत्रकम् सर्वान् कामान् वाप्नोति रामचंद्र प्रसादतः ब्रह्मग्नो गुरुतल्प गोपी पुरुषः स्तेयी सुरा पोपी वा मात्रो भ्रात्रो विहिंसकोपी स्ततम् भोगैक बद्धादरः नित्यं स्तोत्रमिदं जपन् रघुपतिं भक्त्या हृदिस्तं स्मरन् ध्यायन्मुक्तिमुपैति किम् पुनरसौ स्वाचारयुक्तो नरः इति अहल्या अहल्याविरचितं रामचन्द्रस्तोत्रम् सम्पूर्णम्